विद्यामहेश्वराय नमः। सर्वाधिपं पशुपतिं परमं परेशं मायेशमीशममलं निगमाप्यगम्यं विद्याप्रदाननिरतं विभुमष्टमूर्तिं विद्यामहेशशरणं सततं प्रपद्ये। शक्त्याखिलं सृजति श्रेयसमातनोति तृष्णादिदोषनिवहान् विनिपाट्यलोकम् यस्त्रायते भवभयात्तमनन्तरूपं विद्यामहेशशरणं तम सततं प्रपद्ये। यो राजते गुरुपदे च गृह्णाति तत्त्वं ब्रह्मास्म्यहं त्वमसि तत्त्वमसीति वाक्यम् ज्ञानं च गेयमखिलं खलु यस्तमीजे विद्यामहेशशरणं सततं प्रपद्ये। मायां परां परतरस्त्रिगुणां य एव जानाति केवलमहोऽन्यजनो न सक्तः मायापतिं कुलकलाधिपतिं प्रजेशं विद्यामहेशशरणं तमहं प्रपद्ये। यस्यागमाः फलति एव क्रिया हि लोके यस्यागमे किल वदन्ति विचित्रमेतत् ज्ञानं न वा फलति चेति किमत्र गुह्यं विद्यामहेश गुरुदेव मयि प्रसीद। संख्याखिलाय मनसङ्गणनेऽप्यशक्ताः योऽनन्तरुद्ररिति शास्त्रमुखेन सिद्धः सिद्धान्तसिन्धुविमलेन्द्रिवभाति तन्त्रे विद्यामहेशशरणं तमहं प्रपद्ये। मन्त्रैस्तुतश्च परिमण्डितमातृकाभिः बिन्दुपृक्तपरिधौ सुविभर्ति विश्वं यः संकरोति सततं सुखमादधानो विद्यामहेशशरणं तमहं प्रपद्ये। वाग्देवता चरति यस्य कृपाकटाक्षैः कण्ठे लसत्यविरतं सुजनस्य विद्या अक्षान्तराक्षरविभूषमधिष्ठितो यो विद्यामहेशशरणं तमहं प्रपद्ये। विद्यामहेश्वरस्येदं योऽष्टकं श्रद्धया पठेत् क्षिप्रं ज्ञानमवाप्नोति सुखेन सह मोदते।